कुल
विभीषणवरप्रदः सीतानन्दकरो रामो
रुक्मिणी प्राणनाथश्च सत्यभामा गंगा च यमुना।
शिवः संकर्षणः शम्भुः
श्रीराधिकानाथसहस्रं नाम कीर्तनं स्मरणात्
काशीनां खंडनं मृत्युनाशनं वैष्णवानां प्रियकरं महारोगनिवारणं ब्रह्महत्यासुरापानं कम कायम यत् पापं पापसंभवं सहस्रनाम पठनात् सर्वं नश्यति तत्क्षणात् महादारिद्र्ययुक्तो यो वैष्णवो विष्णुभक्तिमान् कार्तिक्यां संपठेत् रात्रौ शत शांताय विष्णु भक्ति रताय च गोदान ब्रह्म यज्ञादे वाजपेय शतस्य च अश्वमेध सहस्रस्य फलं पाठे भवेद् ध्रुवम् एकादश्यां नरस्नात्वा सुगंधि द्रव्य तैलके आहारं ब्राह्मणे दक्षिणां स्वर्णभूषणं तत आरम्भकर्तास्मात् सर्वं प्राप्नोति मानवः शतावृत्तं सहस्रं च यः पठेत् वैष्णवो जनः श्रीवृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात् यद्गृहे पुस्तकं देवि न मारे न च दुर्भिक्षं नोपसर्गभयं क्वचित् सर्पादि भूतयक्षाद्या नश्यन्ति नात्र संशयः श्रीगोपालो महादेवी वसेत्तस्य गृहे सदा गृहे यत्र सहस्रं च नाम्नां तिष्ठति इति श्री सम्मोहन तंत्रे पार्वतीश्वर संवादे श्री गोपाल सहस्रनाम स्तोत्रम् संपूर्णम् श्री कृष्णार्पणमस्तु।